जानकीकृतं पार्वतीस्तोत्रम्। जानकी उवाच। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तुते। सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तुते। हे गौरीपतिमर्मग्ने पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेश्ये सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तुते। क्षुत्तृष्णेच्छा दया श्रद्धा निद्रा तन्द्रस्मृतिर्क्षमा एतास्तव कलाः सर्वाः नारायणी नमोऽस्तुते। लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्ति वृद्धयः एतास्त्व कलाः सर्वाः सर्वरूपे नमोऽस्तुते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वानिर्वचनीये च महामाये नमोऽस्तुते। शिवे शङ्करसौभाग्ययुक्ते सौभाग्यदायिनि हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तुते। स्तोत्राणेन या स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या ताः लभन्ति हरिं पतिम्। इह कान्तसुखं भुक्त्वा पतिं प्राप्त्या परात्परं दिव्यं स्यन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिम्। श्रीब्रह्मवैवर्तपुराणे जानकीकृतं पार्वतीस्तोत्रं सम्पूर्णम्।